अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् भगवानुवाच लोकेऽस्मिन् विविधा निष्ठा या प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न क्षणमपि यावु तिष्ठत्य कर्मकृत् कार्यते न सत्कर्म सर्वप्रकृतिरेणैः कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरन् इन्द्रियार्थान् निगूढात्मा विद्याचारः स उच्यते इन्द्रियाणि मनसा यं ज्ञानवतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्मज्ञायो ह्यकर्मणः शरीरयात्रापि चते न प्रसिद्धेन कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय उक्तसङ्गसमाचर सः यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्यध्वम् एषा उष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दानप्रदायेभ्यो यो भुङ्क्ते तेन एव सः शिष्टास्तिनः सन्तो मुच्यन्ते सर्वकीर्तिशैः भुञ्जते ते त्वं पापः एव च तद्यत्मकारणात् अन्नात् भवति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अखायुर्रामो मोघं पार्थ सतीपति यस्मात् देवस्य आत्मवित्तस्य मानवः आत्मन्येव सन्तुष्टः तस्य कार्यं न विद्यते न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धम् आस्तिदाचरकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि निरीक्षणं न वर्तेयं चातु कर्मण्यतन्द्रितः मम वर्णानुवर्तन्ते मनुष्याः सर्वसः श्रीदेवी मे लोकाः न कुर्यां कर्मचेदः सङ्करस्य च कट्टास्याम् उपहन्यामि मा विद्वांसो यदा कुर्वन्ति भारत कुर्यात् विद्वांसदासक्तः इति लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते प्रियमाणानि पुनः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्पूर्णाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्ममो भूत्वा युध्यस्वविगतज्वरः केवलमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः सूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढां तान् विद्धि नष्टानुचेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानहि प्रकृतिं याति भूतानि निग्रहः किं भविष्यति इन्द्रियस्याग्रे रागद्वेषौ व्यवस्थितौ त्रयोर्नवसमागच्छेत् तौ हास्य परिपन्थिनौ श्रेयान् स्वधर्मो विघ्नः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुनोवाच
दैनम् धूमेन क्रियते वह्निः यदा दक्षोमलेन च यदोर्वेणामृतो गर्भः तदा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयेतेषः ज्ञानमावृत्यते तस्मात् त्वमिन्द्रियाण्यादौ नियम्य वर्तर्षभ पाप्नानं प्रलहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परां याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संसर्ग्यात्मानमात्मना देहि शत्रुं महाबाहो कामरूपं दुरासदम् एवं बुद्धे परं बुद्ध्वा संसर्ग्यात्मानमात्मना देहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम 3. अध्यायः।